श्रीगुरुभ्यो नमः। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। अत्र तर्कताण्डवस्य अनुवादः नाम कञ्चन विषयमधिकृत्य अत्र अनुवादः क्रियते। विषयश्च गदाधरभट्टाचार्यः व्युत्पत्तिवादग्रन्थे तत्पुरुषसमासविचारवेलायां स्वमते पूर्वपदे लक्षणा स्वीक्रियते इति प्रतिपादयन् तत्र प्रसङ्गानुप्रसङ्गेन तत्पुरुषसमासे लक्षणा न स्वीक्रियते किन्तु लुप्तविभक्तिस्मरणेन एव तत्र शाब्दबोधः उपपादनीयः इति यत् मतं द्वैतमतं तन् पूर्वपक्षयित्वा तत्र स्वसिद्धान्तम् अस्थापयत् गदाधरभट्टाचार्यः। तत्र तस्य खण्डनं व्यासराजैः तर्कताण्डवे कृतमस्ति। तमधिकृत्य तत्र तं विषयमधिकृत्य द्वैतसिद्धान्तम् अत्र निरूपयामि। तत्र प्रथमतः पूर्वपक्षं निरूपयामि। नाम इदानीं व्युत्पत्तिवादे याः युक्तयः उक्ताः सन्ति तं प्रथमतः निरूपयामि। तत्र कथं नैयायिकमतानुसारेण कथं तत्र क्रमः इति चेत् राजपुरुषः इति नाम राज्ञः पुरुषः राजपुरुषः इत्यनेन राजपुरुषः इति षष्ठीसमासानन्तरं तत्र पूर्वपदे राजपदस्य राजनिरूपितस्वत्ववति लक्षणा स्वीकृता। तथा च राजनिरूपितस्वत्ववान् भवति पुरुषः इति कृत्वा तर्हि पूर्वपदस्य राजनिरूपितस्वत्ववान् इत्यर्थः उत्तरपुरुषपदस्य च पुरुषः इत्यर्थः। तथा च स्वत्ववतः पुरुषस्य च अभेदसद्भावात् राजनिरूपितस्वत्वविशिष्टः प्रकारः भवति, अभेदः संसर्गः भवति, पुरुषः विशेष्यः भवति। तथा च पुरुषत्वावच्छिन्न विशेष्यतानिरूपित अभेदसंसर्गावच्छिन्न राजनिरूपितस्वत्वविशिष्टत्वावच्छिन्न प्रकारताशाली शाब्दबोधः पुरुषः राजनिरूपितस्वत्वविशिष्टाभिन्नः इति शाब्दबोधः तन्मतानुसारेण भवति। तत्र च पूर्वपदे लक्षणा स्वीक्रियते कुतः इत्याकाङ्क्षायां तेषां कश्चन नियमः वर्तते। निपातातिरिक्तनामार्थयोः अभेदसम्बन्धेनैव अन्वयः इति नियमः वर्तते। तन्नियमसद्भावात् ते किं कुर्वन्ति, यदि इदानीं तस्य नियमस्य च अयमर्थः निपातातिरिक्तः यः नामार्थः तस्य अभेदसम्बन्धेनैव अन्वयः स्वीक्रियते, भेदसम्बन्धेन च अन्वयः न स्वीक्रियते इति नियमार्थः। तथा च यदि राजपुरुषः इति षष्ठी तत्पुरुषसमासे राजपदस्य राजनिरूपितस्वत्ववति लक्षणां न स्वीकुर्मः तदा राजपदस्य स च निपातातिरिक्तः नाम राजपदस्य यः अर्थः राजा स च निपातातिरिक्तनामार्थः भवति। एवं पुरुषपदस्य यः अर्थः पुरुषः सोऽपि निपातातिरिक्तनामार्थः भवति इति कृत्वा लक्षणा अस्वीकारपक्षे स्वत्वसम्बन्धेन अन्वयः वक्तव्यः। तर्हि स्वत्वसम्बन्धेन अन्वयः उपपादनेश्च स्वत्वरूपसम्बन्धः भेदसम्बन्धः भवति इत्यतः तर्हि भेदसम्बन्धेन अन्वयस्वीकारे अयं नियमः बाधकः भवति इत्यतः बाधकस्य सद्भावात् लक्षणा स्वीक्रियते। तर्हि लक्षणा अस्वीकारे इदं बाधकं, लक्षणा स्वीकारे च अयं नियमः बाधकः, लक्षणा स्वीकारे च अयं नियमः साधकः इति तैः प्रतिपादितं। तत्र च उपक्रमः कृतः पूर्वपक्ष नाम द्वैतमतं पूर्वपक्षः कृतः। तत्र पूर्वपक्षे उपक्रमः एवं तत्र निरूपितं। द्वैतमते च राजपुरुषः इत्यत्र कथं क्रमः इत्युक्ते लुप्तविभक्तिस्मरणम् अस्माभिः कल्प्यते। तथा च राजपुरुषः इत्यनेन लुप्ता या षष्ठीविभक्तिः तस्य स्मरणं कल्पयित्वा तस्य च यः अर्थः स्वत्वं यः अर्थः सः एव तस्मिन्नेव स्वत्वे राजपदार्थः प्रकारविधेया भासते। तथा सति विग्रहेण यादृशः शाब्दबोधः नाम राज्ञः पुरुषः इति विग्रहेण यादृशः शाब्दबोधः तादृशशाब्दबोधः राजपुरुषः इत्यनेनापि भवति इत्यतः तत्र पूर्वपदे लक्षणा न स्वीकर्तव्या इति उच्यते। इदं सम्यक् नास्ति इति गदाधरभट्टाचार्यः निरूपितवान्। तत्र तेषां कः अभिप्रायः अस्ति इत्युक्ते भवता पूर्वपदे लुप्तविभक्तिस्मरणं यत् कल्प्यते तत् सम्यक् नास्ति। कुतः अतिरिक्तकार्यकारणभावः भवता कल्पनीयः भवति इति
गदाधरभट्टाचार्यः वदति कुतः इत्युक्ते यस्मिन् स्थले राजपुरुषः इत्यत्र विद्यमानराजपदं लाक्षणिकम् इति मतिरस्ति। नाम यदा राजपदे लाक्षणिकग्रहः वर्तते तदा उभयमतेपि कस्मिंश्चिदर्थे लक्षणां स्वीकृत्य नाम राजनिर्मितस्वत्वविशिष्टे लक्षणां स्वीकृत्य तदा शाब्दबोधम् उपपादयामः। तर्हि उभयस्मिन्नपि मते अभेदसंसर्गकशाब्दबोधं प्रति काचन कारणसामग्री क्लिप्ता वर्तते। यदि भवता सर्वत्र इदं नाम सर्वत्र लक्षणा न सर्वत्र नाम यदा यदा तत्पुरुषसमासः क्रियते तदा तदा पूर्वपदे लक्षणा न स्वीक्रियते, रीत्यन्तरेण तत्र शाब्दबोधः उपपाद्यते चेत् तत्र रीत्यन्तरं प्रति तत्र कारणान्तरं कल्पनीयं। तर्हि मम मते च कुत्रचित् लक्षणाग्रहः उभयस्मिन्नपि मते सिद्धः। तादृशलक्षणाग्रहघटिता या सामग्री सैव सामग्री सर्वत्र भवति। सर्वत्र नाम यत्र यत्र तत्पुरुषसमासेन शाब्दबोधः भवति तत्र सर्वत्र सा सामग्री वर्तते इत्यतः एकैव कार्यकारणभावः मम मते कल्प्यते। परन्तु भवान् क्वचित् लक्षणाग्रहसत्त्वे लक्षणाग्रहघटितसामग्र्या शाब्दबोधः भवति, यत्र च लक्षणाग्रहः नास्ति तदा च लुप्तविभक्तिस्मरणं कल्पयित्वा शाब्दबोधं वर्णयति, तदा च उभयविधकार्यकारणभावः स्वीकर्तव्यः इत्यतः भवतां मते इदं गौरवं भवति, मम मते च लाघवमस्ति इति अत्र गदाधरभट्टाचार्यः निरूपयति। तथा अस्मन्मते च इदानीम् अस्माभिरपि किम् उच्यते, अतिरिक्तं कल्प्यते वा इति चेत् अस्माभिरपि अतिरिक्तं न कल्प्यते। कुतः? लुप्तविभक्तिस्मरणमिति कुत्रापि क्लिप्तमिति न, कुत्रचित् लुप्तविभक्तिस्मरणं तु क्लिप्तमेव इति अस्माभिः एवम् उत्तरं दीयते। कुत्र क्लिप्तम् इत्युक्ते दधि पश्यति इत्यादि स्थले समोर्नपुंसकादिति सूत्रेण नपुंसके सति नपुंसक यत् पदं नपुंसकं तत्पदोत्तर सुविभक्तिः एवम् अम्विभक्तेः सुविभक्तेः अम्विभक्तेश्च लोपः भवति इति सूत्रं वदति इत्यतः तेन सूत्रेण सु इति प्रत्ययस्य अम् इति प्रत्ययस्य च लोपः जातः। एवं सति दधि पश्यति इत्यनेन दधि इति केवलं प्रकृतिर्वर्तते, परन्तु शब्दप्रयोगः कृतः तत्र च दधिपदार्थः दर्शनपदार्थे साक्षादन्वयः न भवति। इदं द्वैतमते इति न, नैयायिकमतेपि अत्र साक्षात् शाब्दबोधः न स्वीक्रियते। कुतः? तन्नियमसत्वादेव निपातातिरिक्तनामार्थयोः अभेदेनैव अन्वयः इति नियमसत्वात्। एवं धात्वर्थप्रातिपदिकार्थयोः अपि किञ्चित् विभक्त्यर्थं द्वारीकृत्यैव अन्वयः इति च वर्तते इत्यतः दधि पश्यति इत्यादि स्थले साक्षात् दधिपदार्थस्य दर्शनरूपधात्वर्थेन साकम् अन्वयः न भवति इत्यतः तत्र तैरपि लुप्तविभक्तिस्मरणं कल्पितं। तर्हि तत्र लुप्तविभक्तिस्मरणं कल्पितं तद् यथा भवता तत्र कल्पितं तद् अहं दधि पश्यति इत्यत्रापि कल्पयामि, एवं राजपुरुषः इत्यादि स्थलेपि कल्पयामि इति अत्र अस्माकम् एवम् उत्तरमस्ति। तदुपरि सः किं वदति इत्युक्ते सर्वत्र नियमसद्भावात् इदं न कल्पनीयं। नाम नियमसत्वात् अत्र लुप्तविभक्तिस्मरणकल्पनस्य अपेक्षा नास्ति, लुप्तविभक्तिस्मरणकल्पनस्य अत्र अपेक्षा नास्ति इति सः वदति। तत्र वयं वदामः नाम अत्र नाम दधि पश्यति इत्यत्र लुप्तविभक्तिस्मरणं कल्पनस्य आवश्यकत्वमस्ति चेदपि राजपुरुषः इत्यत्र लुप्तविभक्तिस्मरणकल्पनस्य अपेक्षा नास्ति इति सः वदति। पूर्वपदे लक्षणां स्वीकृत्य उपपादयितुं शक्यते चेत् कुतः लुप्तविभक्तिस्मरणं कल्पनीयम् इति सः शङ्कां करोति नैयायिकः। तदा पुनः वयं शङ्कां कुर्मः, भोः लुप्तविभक्तिस्मरणम् अत्र राजपुरुषः इत्यत्र न कल्पनीयं, पूर्वपदे लक्षणां स्वीकृत्य उपपादनीयं, शाब्दबोधः उपपादनीयश्चेत् तर्हि तुल्यन्यायेन दधि पश्यति इत्यत्रापि दधिपदस्य दधिकर्मके नाम दधिनिष्ठकर्मतानिरूपके लक्षणां स्वीकृत्य तत्रापि पश्यति इत्यत्र दर्शनरूपधात्वर्थेन साकम् अभेदान्वयः वक्तुं शक्यते चेत् तत्रापि भवान् लुप्तविभक्तिस्मरणं मा कल्पयतु इति इदानीम् अस्माभिः तदुपरि आपादनं क्रियते। तदा सः वदति दधि पश्यति इत्यत्र यदि लुप्तविभक्तिस्मरणं न कल्प्यते तदा क्लेशः भवति। कः क्लेशः? दधिपदस्य नाम दधिपदं द्वितीयेतरविभक्त्यन्तम् इति भ्रमः अस्ति। तदानीमपि किं स्यात्, दधि पश्यति इति प्रयोगेन दधिकर्मके लक्षणां स्वीकृत्य अभेदान्वयबोधः स्यात्। नाम
दर्शनरूपधात्वर्थेन साकम् अभेदान्वयबोधः स्यात्। तद्वारणार्थम् आकाङ्क्षा कल्पनीया। आकाङ्क्षा च कीदृशी आकाङ्क्षा कल्पनीया इत्युक्ते द्वितीया विभक्त्यन्तदधिपदसमभिव्याहृतदर्शनधातुः इति आकाङ्क्षां कल्पयित्वा तत्र शाब्दबोधः उपपादनीयः। नाम कुत इत्युक्ते द्वितीयेतरविभक्त्यन्तत्वभ्रमदशायां तादृशशाब्दबोधवारणार्थं। यदा च ईदृश आकाङ्क्षा वर्तते तदा तु द्वितीयेतरविभक्त्यन्तत्वभ्रमः न भवति इति। यदा च द्वितीयेतरविभक्त्यन्तत्वभ्रमः वर्तते तदा आकाङ्क्षाज्ञानं न भवति। कुतः? द्वितीयान्तत्वं तदा दधिपदस्य न ज्ञायते पुरुषस्य इति कृत्वा तदानीं द्वितीयेतरविभक्त्यन्तत्वभ्रमदशायां दधिकर्मकः पश्यति इत्यादि शाब्दबोधः वार्यते। तर्हि एतदर्थं नाम द्वितीयान्तदधिपदसमविव्याहृत दर्शनपद पश्यति इति धातुपदमस्ति। तर्हि धातुपदधर्मिके दधिपदसमभिव्याहारज्ञानस्य कारणत्वं कल्पनीयम्। एतादृशकारणत्वम् अन्यथा अनुपपत्या तत्र विभक्तिस्मरणं कल्पनीयं। विभक्तिस्मरणं न कल्प्यते चेत् तत्र किं न भवति, केवलं प्रकृतिरेव अवशिष्यते इत्यतः द्वितीयान्तत्वं तत्र दधिपदस्य न भवति इत्यतः एतादृश आकाङ्क्षाज्ञानमेव न भवति इत्यतः अग्रे दधिकर्मकदर्शनान्वयबोधः नैव भवति। तर्हि तथा च अन्यत्र किम् आपादनवारण द्वितीयेतरविभक्त्यन्तत्वभ्रमदशायां शाब्दबोधवारणार्थं काचन आकाङ्क्षा कल्पनीया। तादृश आकाङ्क्षा अन्यथा अनुपपत्या विलुप्तविभक्तिस्मरणं कल्प्यते इति सः वदति। तर्हि तुल्यम् अत्रापि कल्पयतु। राजपुरुषः इत्यत्रापि राजपदस्यापि द्वितीयेतरविभक्त्यन्तत्वभ्रमदशायां तत्रापि किं भवति? तदा राजनिरूपितस्वत्वविशिष्टा भिन्नः पुरुषः इत्यादि शाब्दबोधवारणार्थम् अत्रापि भवान् आकाङ्क्षां कल्पयतु इति चेत् अवश्यम् अत्रापि आकाङ्क्षा कल्पनीया। किं वारणार्थम्? अतिप्रसङ्गवारणार्थं। परन्तु आकाङ्क्षा किमिति कल्प्यते? राजपुरुष अव्ययितोत्तरपुरुषपदं पुरुषपद अव्ययितपूर्वराजपदम् इत्येव तत्र आकाङ्क्षा कल्प्यते इत्यतः तर्हि एतादृश आकाङ्क्षा कल्पनायां विभक्तिस्मरणं कल्पनीयमिति नियमो नास्ति। तर्हि अत्र लुप्तविभक्तिस्मरणं प्रयोजकं न भवति एतादृश आकाङ्क्षां प्रति। परन्तु पूर्वञ्च तादृश आकाङ्क्षां प्रति लुप्तविभक्तिस्मरणं प्रयोजकं भवति इति कृत्वा तत्र लुप्तविभक्तिस्मरणं कल्प्यते। अत्र च तथा न भवति इत्यतः अत्र लुप्तविभक्तिस्मरणकल्पनस्य अपेक्षा नास्ति। पुनरपि अत्र आकाङ्क्षा क्रियते द्वैतिभिः, भोः लुप्तविभक्तिस्मरणं भवान् अत्र न कल्पयति, यतोहि अत्र ईदृश आकाङ्क्षा भवता कल्पिता। तद्वदेव दधिपश्यति इत्यत्रापि दधिपदाव्ययितोत्तर दर्शनधातुः इति भवान् कल्पयतु इति चेत् तत्र सः किं वदति? क्वचित् दधिपश्यति इति प्रयोगः क्रियते, क्वचित् पश्यति दधि इति प्रयोगः क्रियते, क्वचित् पश्यति चैत्रो दधि इति प्रयोगः क्रियते इत्यतः तत्र अस्माभिः एतादृश आकाङ्क्षा कल्पयितुमेव न शक्यते। नाम त्रिषु स्थलेषु अपि शाब्दबोधः भवति, दधिकर्मकदर्शन अन्वयबोधः भवति, परन्तु त्रिषु स्थलेषु अपि उक्त आकाङ्क्षा न भवति। नाम किं? दधिपद अव्ययितोत्तर दर्शनधातुरूपसमभिव्याहारः न भवति इत्यतः अत्र व्यभिचारप्रसक्तिर्भवति, व्यतिरेकविचारप्रसक्तिर्भवति इत्यतः तत्र च किं कल्पनीयं? द्वितीयान्तदधिपदसमभिव्याहृतदर्शनधातुः इत्येव तत्र आकाङ्क्षा कल्पनीया। राजपुरुषः इत्यत्र तावत् तादृश आकाङ्क्षायाः अपेक्षा नास्ति इत्यतः अन्यथा अनुपत्तिर्नास्ति इत्यतः दधिपश्यति इत्यत्र मया लुप्तविभक्तिस्मरणं कल्प्यते, राजपुरुषः इत्यत्र लुप्तविभक्तिस्मरणं मया न कल्प्यते इति नैयायिकः वदति। तथा च किं जातम्? अस्माकं मते गौरवमिति स्थितं। कुतः? क्वचित् लुप्तविभक्तिस्मरणात् शाब्दबोधः, क्वचित् लक्षणाग्रहेण शाब्दबोधः भवति इत्यतः उभयविधकार्यकारणभावः अस्माभिः कल्पनीयः इति गौरवं भवति इति स्थितं। तत्र व्यासराजैः चन्द्रिकाचार्यैः एवं उक्तं। तर्हि इदानीम् अस्माकं मते बाधकद्वयमस्ति। किं? गौरवम् एकं बाधकं, नाम लुप्तविभक्तिस्मरणकल्पने बाधकम् एकम्, एवं लक्षण अकल्पने च एकं बाधकम् इति अस्ति। लुप्तविभक्तिस्मरणकल्पने च गौरवं बाधकं भवति, एवं लक्षण अकल्पने च नियमः एव बाधकः भवति इति इदानीं पूर्वपक्षः स्थितः।
तत्र चन्द्रिकाचार्यैः उक्तं प्रथमं ते किं वदन्ति इत्युक्ते नियमः यः बाधकत्वेन भवता उपन्यस्तः अथवा लक्षणा स्वीकर्तव्या इत्यत्र साधकत्वेन यः नियमः भवता उक्तः सः नियम एव असिद्धः। यदि एवं नियमं स्वीकुर्मः नाम नामार्थयोः अभेदसम्बन्धेनैव अन्वयः इति वयं नियमं स्वीकुर्मः, भेदसम्बन्धेन अन्वयो न भवति इति नियमं स्वीकुर्मः, तदा चन्द्र इव मुखं घटः पटो न इत्यादि स्थले न इति निपातः, चन्द्र इव मुखम् इत्यत्र इव इति निपातः, तत्तदर्थे नयर्थभेदे एवं इवार्थसादृश्ये च प्रतियोगितासम्बन्धेन अन्वयः भवति। तर्हि प्रतियोगितारूपसम्बन्धः इदानीं भेदसम्बन्धः, तत्र अन्वयः भवति इति कृत्वा नियमः त्यक्तव्यः अथवा तत्र अभेदसम्बन्धेन अन्वयो वा उपपादनीयः। तदर्थं भवता तत्र किं कृतं निपातातिरिक्तत्वम् इति निवेशः कृतः। तर्हि यथा निपातातिरिक्तत्वनिवेशनं कृत्वा नियमः रक्षितः, क्वचित् भेदसम्बन्धेन अन्वयश्च स्वीकृतः। तर्हि प्रकृतेपि तत्पुरुषसमासस्थलेपि किं कुर्वन्तु यथा निपातातिरिक्तत्वं विशेषणं दत्तं तद्वत् तत्पुरुषसमासातिरिक्तत्वमपि विशेषणं भवन्तः ददतु। तथा सति किं भवति तत्पुरुषातिरिक्तः नाम समासघटक अर्थातिरिक्तः निपातातिरिक्तः यः नामार्थः तस्यैव अभेदसम्बन्धेन अन्वयः इति उच्यते चेत् नियमोऽपि रक्षितः भवति। एवं तत्पुरुषस्थले लक्षणा स्वीकार्या इति यः भवता साधकयुक्तिः उच्यते, लक्षणा अस्वीकारे बाधकश्च सः नियमः इति उच्यते, सः एव इदानीं किं भवति खण्डितः भवति इति उक्तम्। तत्र एवं सति गौरवञ्च पूर्वम् आपादितं, तदपि इदानीं वारणीयं। तत्र चन्द्रिकाचार्याणाम् अयम् अभिप्रायः भवता लक्षणा स्वीक्रियते इति उच्यते, तत् सम्यक्। लक्षणा स्वीकर्तव्या चेत् तत्र अन्वयानुपपत्तिरपेक्षते, तात्पर्यानुपपत्तिर्वा अपेक्षते। अन्वयानुपपत्तिश्च न वक्तुं शक्यते इति तत्र चन्द्रिकाचार्येण अभिप्रायः। कुत इत्युक्ते राजपदार्थपुरुषपदार्थयोः पुरुषत्वेन रूपेण वा अथवा द्रव्यत्वेन रूपेण वा अभेदसत्वात् अभेदसम्बन्धेन अन्वयस्य अनुपपत्तिरेव नास्ति उपपत्तिरेव अस्ति इति कृत्वा लक्षणायाः किं प्रयोजकम् अन्वयानुपपत्तिः तदेव नास्ति चेत् प्रयोजिका या अन्वयानुपत्तिः तदेव नास्ति चेत् कथं भवन्तः लक्षणां स्वीकुर्वन्ति। तस्माद् अगत्या भवन्तः लक्षणां प्रति अत्र प्रयोजकीभूता अन्वयानुपत्तिर्नास्ति चेदपि तात्पर्यानुपपत्तिरस्ति सैव प्रयोजिका इति उक्त्वा लक्षणा उपपादनीया। तर्हि तात्पर्यानुपपत्तिः इदानीम् उपपादनीयं। तर्हि तात्पर्यं कुत्र राजपदस्य कुत्र तात्पर्यमस्ति राजनिरूपितस्वत्वविशिष्टे तात्पर्यमस्ति इति भवता वक्तव्यम्। एतादृशतात्पर्यग्राहकं किम् इति इदानीं शङ्का भवति। अगत्या भवता तत्र तात्पर्यग्राहकं तत्पुरुषसमासः समासत्वम् इत्येव वक्तव्यं। तर्हि तत्पुरुषत्वज्ञानं तात्पर्यग्राहकमिति भवता अगत्या अङ्गीकर्तव्यं। कुत इत्युक्ते राजा चासौ पुरुषश्च राजपुरुषः इति कर्मधारयोऽपि भवति, एवं राज्ञः पुरुषः राजपुरुषः इति तत्पुरुषोऽपि भवति, परन्तु उभयथा प्रयोगस्तु एक एव राजपुरुषः। तर्हि सर्वदा राजपुरुषः इत्यत्र भवन्तः लक्षणां न अङ्गीकुर्वन्ति। यदा कर्मधारे समासः तदा पूर्वपदे लक्षणा नास्ति, यदा कर्मधारे समासः तदा पूर्वपदे लक्षणा नास्ति, यदा तत्पुरुषसमासः क्रियते तदा पूर्वपदे लक्षणा वर्तते इत्यतः तत्र विशिष्य तत्पुरुषत्वज्ञानं तात्पर्यग्राहकमिति वक्तव्यं। किञ्चित् समासत्वज्ञानम् इत्यादिकं वक्तुं न शक्यते, तत्पुरुषत्वज्ञानं तात्पर्यग्राहकमिति वक्तव्यम्। इदानीं शङ्का तत्पुरुषत्वज्ञानं वा भवतां कथं भवेत् इति शङ्का। तत्पुरुषत्वज्ञानं कथं भवति इत्युक्ते राज्ञः पुरुषः राज्ञा पुरुषः इति पंचमी विभक्तिर्वा षष्ठी विभक्तिर्वा तृतीया विभक्तिर्वा यदा एतासां विभक्तीनां स्मरणं भवति तदा एव तत्पुरुषत्वज्ञानं भवति। तर्हि तत्पुरुषत्वज्ञानार्थं भवता इदानीम् अगत्या लुप्तविभक्तिस्मरणं कल्पनीयं। तर्हि
लुप्तविभक्तिस्मरणं कल्प्य तत्पुरुषत्वज्ञानं, तत्पुरुषत्वज्ञानेन तात्पर्यज्ञानं, तात्पर्यज्ञानेन अत्र पूर्वपदे एतादृशार्थे लक्षणा इति स्वीकर्तव्यं। तर्हि मम तु मते प्रथमतः यत् भवति लुप्तविभक्तिस्मरणं, तेन च लुप्तविभक्तिस्मरणं भवति चेत् सा विभक्तिः स्मृता, स्मृतस्याः विभक्तेः कश्चन अर्थः तस्मिन्नेव अर्थे राजपदार्थस्य अन्वयः भवति, यथा च पूर्वपदे लक्षणा न स्वीक्रियते इत्यतः मम मते इदानीं गौरवं नास्ति। तर्हि नैयायिकमते एव इदानीं गौरवम् अस्ति। तर्हि वैविध्यकार्यकारणभावे गौरवं नास्ति। एकविधकार्यकारणभावं रक्षितुं भवता प्रथमतः लुप्तविभक्तिस्मरणकल्पनम्, एवं तेन तत्पुरुषत्वज्ञानं, तेन च तात्पर्यग्रहः, तेन च लक्ष्यार्थप्रकारकशाब्दबोधः भवता उपपादनीयः इति। तदपेक्षया द्विविधकार्यकारणभावे गौरवं न भवति इत्यतः तत्पुरुषसमासस्थले पूर्वपदे लक्षणा न स्वीकर्तव्या, किन्तु लुप्तविभक्तिस्मरणेनैव शाब्दबोधः उपपादनीयः। तथा च तर्हि पूर्वपक्षः कथं प्रसक्तः, लक्षणा अकरणे कश्चन बाधकः, सोऽपि बाधकः नियमे तत्पुरुषसमासघटक अर्थभेदनिवेशेन किं भवति, वारणं भवति। नाम लक्षणायाः अकरणे यः बाधकः उक्तः सः बाधकः वारितो भवति। एवं गौरवं यद् आपादितं तच्च इदानीम् एवं रूपेण किं भवति, गौरवमपि वारितं भवति। विपरीतं नैयायिकमते एव गौरवं भवति इत्यतः तत्पुरुषसमासे पूर्वपदे लक्षणा न स्वीकर्तव्या, लुप्तविभक्तिस्मरणेन एव शाब्दबोधः उपपादनीयः। यथा दधिपश्यति इत्यत्र उपपाद्यते तथैव उपपादनीयः इति अत्र द्वैतसिद्धान्तं तन्मतखण्डनपूर्वकं चन्द्रिकाचार्यैः उपपादितं। श्रीकृष्णार्पणमस्तु।